आर्थिकराजधान्यां मुम्बय्यां सिटी ग्रुप् इत्याख्य वाणिज्यिकसमवायस्य निवेशबैङ्के उपाध्यक्षपदवीं समलङ्कुर्वाणः साङ्ख्यिकी विश्लेषकः नित्यानन्दमिश्रः नूनमेव विशिष्टं व्यक्तित्वं धत्ते। प्रविधिक्षेत्रतः स्नातकः IIM इति भारतीयप्रबन्धनसंस्थानं बेङ्गलूरु इत्यतः स्नातकोत्तरो हि आर्थिकजगति प्रसिद्धेषु गोल्ड्मैन् सैक्स्, मॉर्गन् स्टैन्ली, सिटी ग्रुप् हाङ्काङ्ग् भारतादिषु विगताष्टवर्षेभ्यः कार्यरतः तथापि भारतीयसंस्कृतिमनुरक्तः संस्कृतज्ञाननिधिना युञ्जानः असौ विविधविद्यासमुपासकोऽपि। स्वामी रामभद्राचार्यस्य शिष्यो हि अयं यथाकालं विविधसंस्कृतपुस्तकानां सम्पादनम्, अनुवादम्, अक्षरसंयोजनादिकं च विदधानः संस्कृतक्षेत्रेऽपि विश्रूयते। संस्कृतानुरागिणो नित्यानन्दवर्यस्य निरामयप्रकाशनसम्बद्धत्वं प्रविधिक्षेत्रीयं पाटवं च सविशेषम्। विविधक्षेत्रीयसंस्थानेभ्यः समधीताः अपि विना उपाधिना भारतस्य प्राणभूतां संस्कृतिमनुसृत्य संस्कृतभाषामपि सारल्येन अवबोद्धुं, भाषितुं, वैदुष्येण चापि युक्ताः भवितुं शक्नुवन्ति इत्येतदर्थं नित्यानन्दमिश्रवर्यस्य व्यक्तित्वम् आदर्शभूतम्। महोदय, वार्तावलीपक्षतः भवतः स्वागतम्। महोदयः, संस्कृतस्य कीदृशैः वैशिष्ट्यैः प्रभावितः भवान् स्वीयरुचिं संस्कृतं प्रति वर्धितवान्? सन्ति विविधानि वैशिष्ट्यानि। तेषु मुख्यमस्ति संस्कृतस्य वैज्ञानिकसंरचना। यथा संस्कृतस्य वर्णमालाक्रमोऽपि वैज्ञानिकः, तस्मादपि वैज्ञानिकतरो वर्तते संस्कृतव्याकरणस्य शिवसूत्रक्रमः, यमधिकृत्य जर्मनीस्थया वीप्का पीटर्सन् महोदयया महदनुसन्धानं कृतम्। एवमेव संस्कृतस्य वर्णशास्त्रं, व्युत्पत्तिशास्त्रं, छन्दःशास्त्रं, व्याकरणशास्त्रम् एतानि सर्वाण्यपि अत्यन्तवैज्ञानिकानि। संस्कृतस्य शब्दानां रूपसिद्धिस्तु बीजगणितस्य समीकरणानां सिद्धिरेव। अतो हेतोः संस्कृते, संस्कृतव्याकरणे च मम महती रुचिः। वस्तुतस्तु सर्वं खल्विदं गणितम्। कार्यक्षेत्रीयभिन्नपरिस्थित्या सन्नोऽपि भवान् संस्कृताध्ययनदिशि कथं तत्र स्वीयं समायोजनं स्थापयति? हाँ, अस्म्यहम् एकस्मिन् निवेशबैङ्के लब्धजीविकः साङ्ख्यिकी विशेषज्ञः। यद्यपि एतस्यां स्थित्याम् अवकाशस्तु दुर्लभ एव, तथापि संस्कृतस्य कृते येन केन प्रकारेण ब्राह्ममुहूर्ते, निशीथे, शनिरविवासरयोश्च यथासम्भवम् अवकाशम् अर्जामि। अध्यात्मरामायणे पाणिनीयप्रयोगाणां विमर्शः इत्याख्यस्य स्वामी रामभद्राचार्यकृतग्रन्थस्य 400 सहस्राधिकटिप्पणीभिः निःशेषं सम्पादनं मया एकेन वर्षेण प्रतिदिनं ब्राह्ममुहूर्त एव उत्थाय विहितम्। वस्तुतस्तु संस्कृताध्ययनं मम व्यसनम्। किण्डल् मुद्रणालयादि प्रविधिदिशायां भवतः संलग्नता अपि वर्तते। सा संलग्नता कीदृशी? लेटेक् इति तन्त्रांशेन मया अनेकेषां संस्कृतपुस्तकानाम् अक्षरसंयोजनम् अक्रियत, क्रियते च, करिष्यते चापि। किण्डल् एण्ड्राय्ड् इत्यादि उपकरणेषु संस्कृतपुस्तकानां प्रकाशने यत्नरतोऽस्म्यहम् अधुना। अपि च मदीयमित्रेण सुधीरकुडुचकरेण सह निर्णयसागरमुद्रणालयस्य मुद्रणलिपेः पुनर्भवाय च प्रयते। भवान् जानात्येव, निर्णयसागरमुद्रणालयो यो विंशशताब्द्याः पूर्वार्धे संस्कृतप्रकाशने किमप्यद्भुतं कार्यं व्यदधात्। किण्डल् वर्तते, किण्डल् तन्त्रं। तत्र किण्डल् तन्त्रद्वारा संस्कृतविषयक अध्ययनस्य विषये कियत् साफल्यं भवता अनुमीयते? विश्वस्मिन् विश्वे मुख्यासु भाषासु ईबुक् द्वारा नानाविषयाणाम् अध्ययनं वर्धत एव। संस्कृतेपि भविष्यति। संस्कृतपुस्तकप्रकाशने सर्वपुस्तकप्रकाशने इकोनॉमी ऑफ स्केल इति सिद्धान्तः प्रवर्तते। बहूनां प्रकाशितचराणां संस्कृतपुस्तकानां पुनर्मुद्रणं वाणिज्यदृष्ट्या न सम्भवम्। एवमेव बहूनां
अप्रकाशितानां संस्कृतपाण्डुलिपीनामपि मुद्रणं पुस्तकवर्ष्मसु न व्यावहारिकं, परन्तु ईबुक् प्रकाशने नास्ति तादृशो गतिरोधः। यद्येतादृशाः ग्रन्थाः किण्डल्, एण्ड्रायड् इत्याद्योपकरणेषु लभ्येरन् तर्हि ईबुक् द्वारा संस्कृतविषयकाध्ययनम् अवश्यमेव साफल्यं रजिष्यति। वस्तुतः विविधसामाजिकसञ्चारमाध्यमैः अपि संस्कृतं तत्र प्रवर्ध्यते इदानीम्। इदानीं कथं प्रवर्धमानं स्यात् इतोपि? सूचनायुगेऽस्मिन् सामाजिकसञ्चारमाध्यमैः सर्वेपि संस्कृतप्रियाः जनाः यथा रुचि लेखान्, ध्वनिमुद्रणानि, चित्राणि, चलच्चित्राणि च प्राप्तुं प्रकाशयितुं च शक्नुवन्तः। अत एव सर्वेपि संस्कृतपण्डिताः, संस्कृतछात्राश्च विविधसामाजिकसञ्चारमाध्यमेषु यथा भारतीयविद्वत्परिषदादि ईमेल् समूहेषु, फेस्बुक्, ट्विटर्, वाट्साप्, यूट्यूब्, संस्कृत विकिपीडिया आदि माध्यमेषु च सक्रिया भवन्तु। तेषां प्रयासे संस्कृतस्य संवर्धनं भविष्यति इति मे दृढीयान् विश्वासः। महोदय, अत्रागत्य साक्षात्कारं प्रदातुं सौभाग्यवर्धनाय अस्माकं बहु धन्यवादाः भवत्कृते। ममापि महान् परितोषः जातः। धन्यवादः।